ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। विश्वरूपधरं विष्णुं नारायणमनामयं पूर्णानन्दैकविज्ञानं परब्रह्मस्वरूपिणं मनसा संस्मरन् ब्रह्मा तुष्टाव परमेश्वरम्। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् अद्वैतपरमानन्दात्मा यत्परं ब्रह्म भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यश्चाखण्डैकरसात्मा भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यच्च ब्रह्मानन्दामृतं भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यत्तारकं ब्रह्म भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यो ब्रह्मा विष्णुर्महेश्वरः सर्वदेवात्मा भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् ये सर्वे वेदाः साङ्गाः सशाखाः सेतिहासपुराणाः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यो जीवान्तरात्मा भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यः सर्वभूतान्तरात्मा भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् ये देवासुरमनुष्यादिभावाः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यो मत्स्यकूर्माद्यवताराः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् योऽन्तःकरणचतुष्टयात्मा भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यश्च प्राणः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यश्च यमः। भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यश्चान्तकः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यश्च मृत्युः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यश्चामृतम् भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यानि च पञ्चमहाभूतानि भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यस्थावरजङ्गमात्मा भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् ये पञ्चाग्नयः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् याः सप्तमहाव्याहृतयः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् या विद्या भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् या सरस्वती भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् या लक्ष्मीः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् या गौरी भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् या जानकी भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यच्च त्रैलोक्यं भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यः सूर्यः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यः सोमः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यानि च नक्षत्राणि भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् ये च नवग्रहाः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् ये चाष्टौ लोकपालाः। भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् ये च अष्टौ वसवः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् ये च 11 रुद्राः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् ये च 12 भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यच्च भूतं भव्यं भविष्यत् भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यद्ब्रह्माण्डस्य बहिर्व्याप्तम् भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यो हिरण्यगर्भः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् या प्रकृतिः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यश्च ओंकारः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् याश्चतस्रोऽर्धमात्राः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यः परमपुरुषः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यश्च महेश्वरः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यश्च महादेवः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् ॐ नमो भगवते वासुदेवाय भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यो महाविष्णुः भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यः परमात्मा भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् यो विज्ञानात्मा भूर्भुवः सुवः तस्मै वै नमो नमः। ॐ यो ह वै श्रीरामचन्द्रः स भगवान् अद्वैतपरमानन्दात्मा यः सच्चिदानन्द अद्वैतैकचिदात्मा। भूर्भुवः सुवः तस्मै वै नमो नमः। इति तान् ब्रह्मा अब्रवीत् 47 मन्त्रैः नित्यं देवं स्तुतध्वं ततो प्रीतो भवति स्वात्मानं दर्शयति। तस्माद्य एतैर्मन्त्रैः नित्यं देवं स्तौति स देवं पश्यति सोऽमृतत्वं गच्छति इति महोपनिषत्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः।